अथ पञ्चमः सर्गः। सा तु नीलेन विधिवत् स्वारक्षासु समाहिता, सागरस्योत्तरे तीरे साधु सा विनिवेशिता। मैन्दश्च द्विविधश्चोभौ तत्र वानरपुङ्गवौ, विचेरतुश्च ताम् सेनाम् रक्षार्थम् सर्वतो दिशम्। निविष्टायाम् तु सेनायाम् तीरे नदनदीपतेः, पार्श्वस्थम् लक्ष्मणम् दृष्ट्वा रामो वचनमब्रवीत्। शोकश्च किल कालेन गच्छता ह्यपगच्छति, मम चापश्यतः कान्तामहन्यः निवर्धते। न मे दुःखम् प्रिया दूरे, न मे दुःखम् हृतेति च, एतदेवानुशोचामि वयोऽस्याह्यति वर्तते। वाहि वातयतः कान्ता ताम् स्पृष्ट्वा मामपि स्पृश, त्वयि मे गात्र संस्पर्शश्चन्द्रे दृष्टिसमागमः। तन्मे दहति गात्राणि विषम् पीतमिवाशये, हा नाथेति प्रिया सा माम् ह्रियमाणा यदब्रवीत्। तद्वियोगेऽन्धनवता तच्चिन्ता विमलार्चिषा, रात्रिम् दिवम् शरीरम् मे दह्यते मदनाग्निना। अवगाह्यार्णवम् स्वप्स्ये सौमित्रे भवता विना, एवम् च प्रज्वलन् कामो न मा सुप्तम् जले दहेत्। बह्वेतत्कामयानस्य शक्यमेतेन जीवितुम्, यदहं सा च वामोरुरेकाम् धरणिमाश्रितौ। केदारस्येव केदारः सोदकस्य निरूदकः, उपस्नेहेन जीवामि जीवन्तीम् यच्छृणोमि ताम्। कदा न खलु शुश्रोणीम् शतपत्रायते क्षणाम्, विजित्य शत्रून् द्रक्ष्यामि सीताम् स्फीतामिव श्रियम्। कदा सुचारुदन्तोष्ठम् तस्याः पद्मविवाननम्, ईषदुन्नाम्यपास्यामि रसायनमिवातुरः। तौ तस्याः सहितौ पीनौ स्तनौ तालफलोपमौ, कदा नु खलु सोत्कम्पौ श्लिष्यन्त्या माम् भजिष्यतः। सा नूनमसि तापाङ्गी रक्षो मध्यगता सती, मन्नाथानाथहीनेव त्रातारम् नाधिगच्छति। कथम् जनकराजस्य दुहिता मम च प्रिया, राक्षसी मध्यगाशेते स्नुषा दशरथस्य च। अविक्षोभ्यानि रक्षांसि सा विधूयोत्पतिष्यति, विधूय जलदान्नीलान् शशिलेखा शरत्स्विव। स्वभावतनुकानूनम् शोकेनानशनेन च, भूयस्तनुतरा सीता देशकालविपर्ययात्। कदा नु राक्षसेन्द्रस्य निधायोरसि सायकान्, शोकम् प्रत्याहरिष्यामि शोकमुत्सृज्य मानसम्। कदा न खलु मे साध्वी सीतामरसुतोपमा, सोत्कण्ठा कण्ठमालम्ब्य मोक्ष्यत्यानन्दजम् जलम्। कदा शोकमिमम् घोरम् मैथिली विप्रयोगजम्, सहसा विप्रमोक्ष्यामि वासः शुक्लेतरम् यथा। एवम् विलपतस्तस्य तत्र रामस्य धीमतः, दिनक्षयान्मन्दवपुर्भास्करोस्तमुपागमत्। आश्वासितो लक्ष्मणेन रामः सन्ध्यामुपासत, स्मरन् कमलपत्राक्षीम् सीताम् शोकाकुलीकृतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चमः सर्गः।